स्तोत्रेणालमहं प्रवत्मिनमृषा देवा विरिञ्चादयः स्तुत्यानां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः माहात्म्यग्रविचारणप्रकरणे दानातुषस्तोमना दूता स्वां विरुदत्तमोत्तमफलं शम्भो भवच्चेवकः इदं ते युक्तं वा परमशिवकारुण्यजलदे गतौ तिर्यग्रूपं तव पदशिरोदर्शनधिया हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ श्रमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उज्जद्भूषा विशेषमुपगतविनयां द्योतमानादरेकाम् कल्याणीं देवगौरी प्रिय मम कविता कन्यकां प्रचरत्यभितः प्रगल्भवृत्या मदवानेश मनः करीगर्यान् परिगृह्य नयेन भक्तिरज्वा परमस्तानुपदं दृढं नयामुम् धैर्याङ्कुशेन निवृतं रभसा दाकृष्य भक्तिशृङ्खलया हर हर चरणालग्ने हृदया मदेभं बदान छिन्द्यं त्रयैः जटांगटांग सब्रह्मं ब्रह्मण्ड नीलपनिर्जरी विलोल वीचि वल्लरी विराजमान मूर्धनि जगत् जगत् जगज्वलं ललाट पट्ट पावके किशोर चंद्रशेखर रतिपति क्षण हर हर महादेव हर करियर अतिमृदुलो मम चरणा वति कठिनं ते मनो भवानी सा इति विचिकित्सां संत्यजा शिवकदमासीद्गिरौ तदा प्रवेशः सारसनाते नयने तावेव करौ स एव कृतकृत्यः यायेयौ यो भर्गं पदा तीक्षेते सदार्चत स्मरति रुद्राय महारुद्राय कालरुद्राय कल्पान्तरुद्राय वीररुद्राय रुद्ररुद्राय सूररुद्राय अघोररुद्राय मार्ताण्डरुद्राय सोमकलाधरमौळौ कोमला घनकन्दरे महामहसि स्वामिनि गिरिजानादे मामका हृदयं निरन्तरं रमतां दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्यदुःखदुरहङ्कृति दुर्वचांसि सारं त्वदीयचरितं नितरां पिबन्तं गौरी समामिह समुद्र सत्कटाक्षै बम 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 भोले भोले आद्या विद्या हृद्गता निर्गतासि विद्या हृद्या हृद्गता त्वत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावे मुक्तेर्भाजनं राजमौळेः वचसा चरितं वदामि शम्भो रहमुद्योगविदासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदा शिवं नमामि। अकाल मृत्यु मरता काम करता जो चंडाल का काल उसका क्या बिगाड़े भक्त जो महाकाल।
नतिभिर्नुतिभिस्त्वमीश पूजा विधिभिर्ज्ञानसमाधिभिर्न तुष्टः धनुषा मुसलेन चास्मभिर्वा वदते प्रीतिकरं तदा करोमि यदा कृताम्भो निधिसेतुबन्धनः करस्थलादः कृतपर्वतादिपः भवानी ते लङ्घितपद्मसम्भवा तदा शिवार्चस्तव भावनक्षमः चंद बिंदुलाल ज्वाल्यम कंगनम भुजंग मुंडमाल्यम शुंभ पान है पिनाक सज्जनम डाक डम्बरों आवाज बज्जनम जंग जीत नीत भंग खावनम ख्याल प्रेत जाल को खिलावनम असनं गरलं फणिकलापोवसनं चर्म च वाहनं महोक्षः मम दास्यसि किं किमस्ति शम्भो तव पादाम्बुज भक्तिमेव देहि पूजा द्रव्य समृद्धयो वरचिताः पूजां कथं कुर्महे पक्षित्वं न च वाकिटित्वमपि न प्राप्तं मया दुर्लभं जाने मस्तकमङ्घ्रिपल्लवमुमा जाने न तेऽहं विभो अज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा जलधि मदन दक्षो नैव पातालभेदी न च वनमृगयायां नैव लुब्धप्रवीणः असनकुसुमपूषा वस्त्रमुख्यां सपर्यां कथय कथमहं ते कल्पयामिन्दुमौळे शिव तव परिचर्या सन्निधानाय गौर्या भव मम गुणदुर्यां बुद्धिकन्यां प्रदस्ये सकलभुवनबन्धो सच्चिदानन्दसिन्धो सदय हृदय गेहे सर्वदा संसस्त्वम् जननी मृत्युयुतानां सेवया देवतानां न भवति सुकलेश संशयो नास्ति तत्र अजनि अमृतरूपं साम्बमी सम्भजन्ते यह इह परमसौख्यं ते हि धन्या लभन्ते बाणत्वं वृषभत्वमर्धवपुषा भार्यत्वमार्यापते गोणित्वं सखिता मृदङ्गवहता चेत्यादिरूपं ददौ त्वत्पादे नयनार्पणं च कृतवान् त्वद्देहभागो हरिः पूज्यात् पूज्यतरः स हेवैन चेत् को वा तदन्योऽधिकः कञ्चित्कालमुमामहेश भवतः पादारविन्दार्चनैः कञ्चिज्ञानसमाधिभिश्चनतिभिः कञ्चित् कदा कन्ननैः सञ्चित्कञ्चिदवेक्षणैः च नुतिभिः कञ्चित् दशामीदृशीं यः प्राप्नोति मिदा त्वदर्पितमना जीवन्मुक्तः खलु येष जनिं मनोस्य कठिनं तस्मिन्नटानीति मद्राक्षै गिरिसीम्नि कोमलपदन्यासः पुराभ्यसितः नो चेद्दिव्यगृहान्तरस्तु मनस्तल्पेषु वेद्यादिषु प्रायः सत्सु शिलातलेषु नटनं शम्भो किमर्थं तव नित्यं योगी मनः सरोजदल संसार रक्षमस्त्वत्
विक्रमः शम्भो तेन कथं कठोरयमराड्वक्षः कवाटक्षतिः अत्यन्तं मृदुलं त्वदङ्घ्रियुगळहामे मनश्चिन्तया चेतलोचनगोचरं कुरु विभो हस्तेन संवाहये सदुपचारविधिष्वनुबोधितां संविनयां सुहृदं सदुपाश्रितां मम समुद्धरबुद्धिमिमां प्रभो वरगुणेन नवोढवधूमिव बुद्धिस्थिरा भवतु मीश्वरपादपद्मा सक्तावधुर्विरहणीव सदा स्मरन्ति सद्भावना स्मरणदर्शनकीर्तनादि सम्मोहितैव शिवमन्त्रजपेन विन्ते भक्तिर्महेश पदपुष्करमावसन्ति कादम्बनीव कुरुते परितोषवर्षं सम्पूरितो भवति यस्य मनस्तटाकः सज्जन्म सस्यमखिलं सफलं च नान्यात् कल्याणिनां सरसचित्रगतिं सवेगं सर्वेङ्गितज्ञमनगं ध्रुवलक्षणाढ्यं चेतस्तुरङ्गमधिरुह्य चरस्मरारे नीतः समस्तजगतां वृषभाधिरूढः आशापाशक्लेशदुर्वासनादि भेदोदुक्तैर्दिव्यगन्धैरमन्दैः आशासाटिकस्य पादारविन्दं चेतः पेटिं वासितामेतनोतु भूधारतामुदवहज्जडपेक्षया श्रीभूधार एव किमतः सुमते लभस्व केदारमाक्लितमुक्तिमहौषधीनां पादारविन्दभजनं परमेश्वरस्य ध्यानानञ्जनेन समवेक्ष्य तमः प्रदेशं भित्त्वा महाबलिबरीश्वर नाम मन्त्रे दिव्याश्रितं भुजगभूषणमुद्वहन्ति ये पादपद्ममिह ते शिवते कृतार्थः आरूढभक्तिगुणकुञ्चितभावचापयुक्तै शिवस्मरणबाणगणैरमोघै निर्जित्य गिल्पिशरिपूर्न्विजयी सुधीन्द्र आनन्दमावहति सुस्थिरराज्यलक्ष्मी अरहसि रहसि स्वतन्त्रबुद्ध्या वरिवसितुं सुलभः प्रसन्नमूर्तिः अगणितफलदायकं प्रभुर्मे जगदिदि को हृदि राजशेखरोऽस्ति जडतापसुता कलङ्किता कुटिलचरत्वं च नाम्तिमयदेवा अस्ति यदि राजमौळे भवदाभरणस्य नास्मि किं पात्रम् अमितमुदुमृतं मुहुर्दुहं तीं विमलभवत्पदगोष्ठमावसन्तीं सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकाम् बहुविध परितोष बाष्पूरा स्फुटपुलकाङ्कित चारुभोगभूमिं चिरपदफलकाङ्क्षि सेव्यमानां परम सदाशिव भावनां प्रपद्ये क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जनाः
यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मस्तेषितं निश्चितं तस्मान्मामकरक्षणं पशुपते कर्तव्यमेव त्वया वक्षस्थाडनशङ्कया विचलितो वैवस्वतो निर्झराः कोटिरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निवृत्ताश्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम् वक्षस्थाडयमन्तकस्य कठिनापस्मारसंवर्धनं भूभृत्पर्यटनं नमः सुरशिरः कोटिरसङ्घर्षणं कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शम्भो सदाङ्गीं कुरु मार्गावर्तितपादुका पशुपते रङ्गस्य कूर्चायते गण्डूशाम्बुनिशेषनं पुररिपो दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकबलं नव्योपहारायते भक्ति किं न करोत्यहो वनचरो भक्तावतंसायते आनन्दाश्रुभिरातनोति पुलकं नैर्मल्यताच्छादनं वाचा शङ्खमुखस्थितैः च जठरा पूर्तिं चरित्रामृतैः रुद्राक्षैर्वसितेन देववपशो रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्पकं रक्षति अङ्कोलं निजबीजसन्ततिरयस्कान्तोपलं सूचिका स्वाद्वीनैज विभुं लताक्षितिरुहं सिन्धुसरिद्वल्लभं प्राप्नोति यदा तदा पशुपते पादारविन्दद्वयं चेतो वृत्तिरुपेत्यतिष्ठति सदा सा भक्तिरित्युच्यते रोदस्थोयहृतश्रमेण पदिका छायां तरोरुष्टितो भीतस्वस्थगृहं गृहस्थमदिर्दीनः प्रभुं धार्मिकं दीपं समतमसाकुलच्छसिकिनं सीतावृतस्त्वं तदा चेतः सर्वभयापहं रजसुखं शम्भोपदाम्बोरुहम् हंस पद्मवनं समिच्छति यदा नीलाम्बुदं चातकः कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तदा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो गौरीनादभवच्चदाब्जयुगलं कैवल्यसौख्यप्रदम् एको वारिजबान्धवक्षितिनभो व्याप्तं तमो मण्डलं भित्त्वालोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः वेदः किन्न भवस्य हो घनतरं कीदृग्भवेन्मुत्तमः तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव नित्यं सोदरपोषणाय सकलानुद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवता सेवां न जाने विभो मज्जन्मान्तरपुण्यपाकबलतस्त्वं सर्वं सर्वान्तरा शिष्टस्यैव हितेन वा पशुपते ते दक्षिणीयोऽस्म्यहम्
नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्ष चिन्मूर्तये माया सृष्टजगत्त्रयाय सकलाम्नायां संचारिणे सायं ताण्डव सम्भ्रमाय जटिने सेयं नतिः सम्भवे आज्यायामित तेजसे श्रुतिपदैर्वेद्याय साध्यायते विद्यानन्दयतात्मने त्रिजगतः संरक्षणोद्योगिने ध्येयाय किल योगिभिः शिरडगणैर्ध्येयाय मायाविने सम्यक् काण्डव सम्भ्रमाय जटिने सेयं नतिः सम्भवे संध्यागर्मदिनात्ययो हरिकरा गाता प्रभूतानका वानो वारिदगर्चिदं दिविशदां दृष्टिच्चटा चञ्चला भक्तानां परितोषबाष्पविततिर्मृष्टिर्मयूरी शिवा यस्मिन् उज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे कारुण्यामृतवर्षिणीं घनविपद्ग्रीष्मच्छिदाकर्मटं विद्यासस्यफलोदयाय सुमनं संसेव्यमिच्छाकृतिम् नृत्यद्भक्तमयूरमद्रिनिलयं चञ्चज्जटामण्डलम् शम्भो वाञ्छति नीलकन्धर सदा त्वामे मनश्चातकः आकाशेन सिकी समस्तफणिनां नेत्रकलापीनता अनुग्राही प्रणवोपदेशनिनदैकेकीति योगीयते श्यामां शैलसमुद्भवां घनरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे भृङ्गिच्छानटनोत्कटः करिमदग्राही स्फुरन्माधवा आह्लादो नादयतो महासितवपुः पञ्चेषु नाचादृतः सत्पक्षसु मनोवनेषु स पुनः साक्षान्मदीये मनो राजीवे भ्रमरादिपो विहरतां श्रीशैलवासी विभुः।